ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्ति योगः। अर्जुन उवाच एवं सततयुक्ता हे भक्ता स्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेदाते नैयुत्तरमामतः। एत्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्रमचिन्त्यं च कूटस्थं सन्नियमेन्द्रियग्रामं सर्वत्र समुबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोदितकरस्तेषाम् अव्यक्तासस्ततेषाम् अव्यक्ताैकदीर्घोक्तं देवमित्रवाप्यसे। हे कुसर्वाणि कर्माणि मयि सन्न्यस्यमर्पणाम् अनन्येवैव योगेन मां ध्यायन्त उपासते। थैंक यू।